सर्वेभ्यः नमो नमः। मम नाम शिन्दे अमोलः अस्ति। लातूर्नगरे शारदा संस्कृत क्लासेस् इति नाम्ना विशेषवर्गं चालयामि। अस्माकं भारतदेशस्य पंतप्रधानमहोदयः वर्तते नरेन्द्रमोदी महोदयः। सः अतीव अनुभवसम्पन्नः निष्णातः वर्तते, तथा च सर्वेषां जनानाम् उन्नत्यार्थं सदैव कार्यं कुर्वन् अस्ति स्म। परन्तु अस्माकं महाराष्ट्रराज्ये मराठा समाजस्य कृते एतद् आरक्षणस्य प्रश्नः निर्माणः अभवत्। तस्य उपरि महोदयेन एकवारमपि किमपि न उक्तम् इति बहु चिन्तादायकः वर्तते। अस्माकं महाराष्ट्रराज्यस्य मुख्यमन्त्री देवेन्द्र फडणवीस महोदयः वारं वारं वदति अहं केवलम् ओबीसी इति जमातस्य कृते कार्यं करोमि, मराठारक्षणं कदापि न ददामि। एतत् उचितं नास्ति। यूयन् सर्वे बीजेपी भारतीय जनता पार्टी इति महापक्षस्य सदस्याः वर्तन्ते। तर्हि कारणं किं वर्तते? मराठा समाजस्य कृते अपि शैक्षणिकदृष्ट्या आरक्षणम् आवश्यकं वर्तते। सेवायाः कृते इत्युक्ते नौकरी कृते अपि आरक्षणम् आवश्यकमस्ति। अधुना समयः मराठा समाजस्य कृते बहु विघ्नदायकः भवति। बहवः छात्राः, बालकाः, बालिकाः च अध्ययनं कर्तुमपि न शक्नुवन्ति। तर्हि एतावदेव समानता वर्तते वा अस्माकं भारतदेशे, अस्माकं महाराष्ट्रराज्ये इति चिन्तन विषयः वर्तते महोदय। यदि अस्माकं महाराष्ट्रराज्ये मराठा आरक्षणं न मिलिष्यति तर्हि महाराष्ट्रराज्यात् बीजेपी बहिष्कृतः भवितुं शक्नुवन्ति। तर्हि एतस्य चिन्तनं करोतु इति मम। सर्वेषां मराठा समाजस्य अधुना नेतृत्वः करोति आदरणीय माननीय सन्माननीय मनोजदादा जरांगे महोदयः। परन्तु ये राजकीय प्रस्थापिताः जनाः सन्ति तेषां समीपे मराठा आरक्षणस्य उपरि चर्चां कर्तुं समयः अपि न मिलति। एतद् योग्यं नास्ति। सत्तायाः तथा च पदस्य कदापि दुरुपयोगः कोऽपि न करणीयः इति मम विचारः वर्तते। कारणं किं वर्तते? अस्माकं समीपे किमपि अस्तु तत् दीर्घकालपर्यन्तं कदापि न भवति। पदमस्तु अथवा धनमस्तु अथवा सत्ता अपि अस्तु। तर्हि नरेन्द्र मोदी महोदयम् अहं वारं विनन्तिं करोमि। महाराष्ट्रराज्ये आगस्ट् मासस्य 27 दिनाङ्कतः अग्रे मुम्बईं प्रति मोर्चाम् आन्दोलनम् आरम्भं भविष्यति। तावत् पूर्वं महाराष्ट्रराज्यस्य गृहमन्त्री मुख्यमन्त्री देवेन्द्रजी फडणवीस महोदयेन सह भवान् चर्चां करोतु, तथा च मराठा आरक्षणस्य उपरि किमपि मार्गः निष्कासयतु इति मम भवन्तं विनन्ति अस्ति। अधुना मराठा समुदायः संगठितः अभवत् आणि यदा कदा कः अपि समाजः संगठितः भवति तदा तत्र परिवर्तनं भवति एव। तथा च यूयं तु बहु विद्वान् वर्तते। मराठा समाजस्य इतिहास भवान् सम्यक्तया जानाति एव। तर्हि कारणं किं वर्तते? राजकीयदृष्ट्या, शैक्षणिकदृष्ट्या, आर्थिकदृष्ट्या सर्वेषां कृते मराठा समाजस्य जनानां कृते अपि आरक्षणस्य आवश्यकता वर्तते इति समयस्य आवश्यकता अस्ति। अधुना कालः परिवर्तनः अभवत्। तर्हि एतस्य उपरि भवान् चिन्तनं करोतु, तथा च सर्वेषां सामान्यजनानां नागरिकानामपि सर्वतया विकासः भवेयुः। एतदर्थमपि भवान् कार्यं करोतु। धन्यवादः। एक मराठा लाख मराठा। जय भवानी, जय शिवराय।